सर्वोधराय नमः, सर्वमोघाय नमः, वनमन्ये नमः, देवदेशे नमः, विमानस्थाय नमः, वृद्धे नमः, वरदेश्वरी नमः, पञ्चैकप्रियाय नमः, पञ्चत्रैकमञ्जातिसारिणे नमः, पञ्चन्ये नमः, पञ्चभूतेशे नमः, पञ्चसङ्ख्यातधारिणे नमः, शाश्वते नमः, शाश्वतेश्वर्याय नमः, सर्वधाय नमः, सर्वलोकज्ञे नमः, धराय नमः, सरस्वताय नमः, धन्याय नमः, धर्मज्ञे नमः, सर्ववर्धिन्ये नमः, लोकातीताय नमः, गुणातीताय नमः, सर्वातीताय नमः, समाप्तिताय नमः, पञ्चवर्षप्रख्याय नमः, वृन्दचक्रसंयुक्ताय नमः, पूरकाय नमः, रुद्राय नमः, विमलत्रसमाराध्याय नमः, रुद्रात्रे असंगते नमः, ज्ञानमुद्राय नमः, ज्ञानसंज्ञाय नमः, ज्ञानज्ञानस्वरूपिणे नमः, योगमुद्राय नमः, त्रिदण्डेशे नमः, त्रिपुराय नमः, अन्धाय नमः, त्रिपुराय नमः, अद्भुतचारित्राय नमः, पाञ्चरात्रप्रभाविने नमः, अज्ञाताय नमः, अवस्थापितविदन्ये नमः, ओम नमः, ओम आत्माध्यात्मिकाय नमः, ओम आपादगपदविदाय नमः, ओम सर्वापञ्चशासनाय नमः, ओम श्रीचक्रराजमलजाय नमः, ओम श्रीमत्त्रिपुरसुन्दर्ये नमः, ओम श्री शिवाय नमः, ओम श्रीशक्तिकरूपिणे नमः। நானாவது சமர்ப்பதாமி। குங்குமத்தெல்லாம் கீழே வச்சிருங்க। வாழைப்பழம், வெத்தலை பாக்கு, பிரசாதங்கள், வெத்தலை பாக்கு, பிரசாதங்களை விளக்குக்கு முன்னாடி எடுத்து வச்சீங்க। மணி அடிச்சீங்க।